श्रीमद्वाग्भटविरचितम् अष्टाङ्गहृदयं सूत्रस्थानं रोगानुत्पादने अध्यायम्। श्लोक धारयेतु सदा वेगान् हितैषी प्रेत्य चेह च लोभेर्ष्यद्वेषमात्सर्यरागादीनां जितेन्द्रियः। समासः लोभेर्ष्यद्वेषमात्सर्यरागादीनां लोभः च ईर्ष्या च द्वेषः च मात्सर्यं च रागः च आदौ येषां ते तेषां जितेन्द्रियः। जितानि इन्द्रियाणि येन सह हितैषी हितम् इष्यते अनेन इति हितैषी। सन्धि धारयेत् प्लस् तु जस्त्व चर्त्व सन्धि जलां जशो अन्ते करि च प्लस् इह गुणसन्धि आद् गुणः। लोभेर्ष्यद्वेषमात्सर्य रागादीनां प्लस् जितेन्द्रियः अनुस्वारसन्धि मो अनुस्वारः। सन्धि इन्सैड् समासा लोभ प्लस् ईर्ष्य गुणसन्धि आद् गुणः राग प्लस् आदीनां सवर्णदीर्घसन्धि अकः सवर्णे दीर्घः। जित प्लस् इन्द्रियः गुणसन्धि आद् गुणः। हितैषी हित प्लस् एषी वृद्धिसन्धि वृद्धिरेचि। अन्तलिङ्गविभक्तिवचनानि धारयेत् क्रियापदं तु अव्यय सदा अव्यय वेगान् अकारान्त पुल्लिङ्ग द्वितीया विभक्ति बहुवचनं। हितैषी नकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। प्रेत्य अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। च अव्यय इह अव्यय लोभेर्ष्यद्वेषमात्सर्य रागादीनां इकारान्त पुल्लिङ्ग षष्ठी विभक्ति बहुवचनं। जितेन्द्रियः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं। पदार्थ धारयेत् मे सप्रेस् तु बट् सदा always वेगान् urges हितैषी one who wish good प्रेत्य life after death च and इह here लोभेर्ष्यद्वेषमात्सर्य रागादीनां greediness enmity jealousy competition attachment etc. जितेन्द्रियः one who has control over the senses. अन्वय प्रेत्य च इह च हितैषी जितेन्द्रियः सन् लोभेर्ष्यद्वेषमात्सर्य रागादीनां वेगान् तु सदा धारयेत्। अर्थ the one who opt for auspicious life here and hereafter should blissfully curb manasika vegas like lobha, greed, irshya, envy, dvesha, aversion, matsarya, competitive mentality, raga, attachment, etc. with perfect reign over his senses, as they not only cause physical and socio-psychological disturbances to the individual but can also lead to turbulence in eternal life. धन्यवादः।